अथ 20 सर्गः। ततो निविष्टाम् ध्वजिनीम् सुग्रीवेणाभिपालिताम् ददर्श राक्षसोऽभ्येत्य शार्दूलो नाम वीर्यवान्। चारो राक्षसराजस्य रावणस्य दुरात्मनः। तान् दृष्ट्वा सर्वतो व्यग्राम् प्रतिगम्य स राक्षसः आविश्य लङ्काम् वेगेन राजानमिदमब्रवीत्। एष वै वानरर्क्षौभो लङ्काम् समभिवर्तते। अगाधश्चाप्रमेयश्च द्वितीय इव सागरः। पुत्रौ दशरथस्येमौ भ्रातरौ रामलक्ष्मणौ। उत्तमौ रूपसम्पन्नौ सीतायाः पदमागतौ। एतौ सागरमासाद्य सन्निविष्टौ महाद्युते। बलम् चाकाशमावृत्य सर्वतो 10 योजनम्। तत्त्वभूतम् महाराज क्षिप्रम् वेदितुमर्हसि। तव दूता महाराज क्षिप्रमर्हन्ति वेदितुम्। उपप्रदानम् सान्त्वम् वा भेदो वात्र प्रयुज्यताम्। शार्दूलस्य वचः श्रुत्वा रावणो राक्षसेश्वरः उवाच सहसा व्यग्रः सम्प्रधार्यार्थमात्मनः। शुकम् साधु तदा रक्षो वाक्यमर्थविदाम्बरम्। सुग्रीवम् ब्रूहि गत्वाशु राजानम् वचनान् मम। यथा सन्देशमक्लीबम् श्लक्ष्णया परया गिरा। त्वम् वै महाराजकुलप्रसूतो महाबलश्चर्क्षरजः सुतश्च। न कश्चनार्थस्तव नास्त्यनर्थस्तथापि मे भ्रातृसमो हरीश। अहम् यद्यहरम् भार्याम् राजपुत्रस्य धीमतः। किम् तत्र तव सुग्रीव किष्किन्धाम् प्रतिगम्यताम्। न हीयम् हरिभिर्लङ्का प्राप्तुम् शक्या कथञ्चन। देवैरपि स गन्धर्वैः किम् पुनर्नरवानरैः। स तदा राक्षसेन्द्रेण सन्दिष्टो रजनीचरः। शुको विहङ्गमो भूत्वा तूर्णमाप्लुत्य चाम्बरम्। स गत्वा दूरमध्वानमुपर्युपरि सागरम्। संस्थितो ह्यम्बरे वाक्यम् सुग्रीवमिदमब्रवीत्। सर्वमुक्तम् यथादिष्टम् रावणेन दुरात्मना। तत्प्रापयन्तम् वचनम् तूर्णमाप्लुत्य वानराः। प्रापद्यन्त तदा क्षिप्रम् लोप्तुम् हन्तुम् च मुष्टिभिः। सर्वैः प्लवङ्गैः प्रसभम् निगृहीतो निशाचरः। गगनाद्भूतले चाशु प्रतिगृह्यावतारितः। वानरैः पीड्यमानस्तु शुको वचनमब्रवीत्। न दूतान् घ्नन्ति काकुत्स्थवार्यन्ताम् साधु वानराः। यस्तु हित्वा मतम् भर्तुः स्वमतम् सम्प्रधारयेत्। अनुक्तवादी दूतः सन् स दूतो वधमर्हति। शुकस्य वचनम् रामः श्रुत्वा तु परिदेवितम्। उवाच मावधिष्ठेति घ्नतः शाखामृगर्षभान्। स च पत्रलघुर्भूत्वा हरिभिर्दर्शिते भये। अन्तरिक्षे स्थितो भूत्वा पुनर्वचनमब्रवीत्। सुग्रीवसत्त्वसम्पन्न महाबलपराक्रमा। किम् मया खलु वक्तव्यो रावणो लोकरावणः। स एव मुक्तः प्लवगाधिपस्तदा प्लवङ्गमानामृषभो महाबलः। उवाच वाक्यम् रजनीचरस्य चारम् शुकम् शुद्धमदीनसत्त्वः। न मेऽसि मित्रम् न तथानुकम्प्यो न चोपकर्तासि न मे प्रियोऽसि। अरिश्च रामस्य सहानुबन्धस्ततोऽसि वालीव वधार्हवध्यः। निहन्यहम् त्वाम् ससुतम् सबन्धुम् सज्ञातिवर्ग्यम् रजनीचरेश। लङ्काम् च सर्वाम् महता बलेन सर्वैः करिष्यामि समेत्य भस्म। न मोक्ष्यसे रावण राघवस्य सुरैः सहेन्द्रैरपि मूढगुप्तः। अन्तर्हितः सूर्यपथम् गतोऽपि तथैव पातालमनुप्रविष्टः। गिरीशपादाम्बुजसङ्गतो वाहतोऽसि रामेण सहानुजस्त्वम्। तस्य ते 3 लोकेषु न पिशाचम् न राक्षसम्। त्रातारम् नानुपश्यामि न गन्धर्वम् न चासुरम्। अवधीस्त्वम् जरावृद्धम् गृध्रराजम् जटायुषम्।
किम् नु ते रामसान्निध्ये सकाशे लक्ष्मणस्य च हृता सीता विशालाक्षी याम् त्वम् गृह्य न बुध्यसे महाबलम् महात्मानम् दुराधर्षम् सुरैरपि न बुध्यसे रघुश्रेष्ठम् यस्ते प्राणान् हरिष्यति ततो ब्रवीद्वालिसुतोऽप्यङ्गदो हरिसत्तमः नायम् दूतो महाराज चारकः प्रतिभाति मे तुलितम् हि बलम् सर्वमनेन तव तिष्ठता गृह्यताम् मागमल्लङ्कामेतद्धि मम रोचते ततो राज्ञा समादिष्टाः समुत्पत्य बलीमुखाः जगृहुश्च बबन्धुश्च विलपन्तमनाथवत् शुकस्तु वानरैश्चण्डैस्तत्र तैः सम्प्रपीडितः व्याचुक्रोशमहात्मानम् रामम् दशरथात्मजम् लुप्येते मे बलात् पक्षो भिद्येते मे तथाक्षिणी याम् च रात्रिम् मरिष्यामि जाये रात्रिम् च यामहम् एतस्मिन्नन्तरे काले यन्मया ह्यशुभम् कृतम् सर्वम् तदुपपद्येथा जह्याञ्चेद्यदि जीवितम् नाघातयत्तदा रामः श्रुत्वा तत्परिदेवितम् वानरानब्रवीद्रामो मुच्यताम् दूत आगतः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 20 सर्गः।